तारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। जय श्रीमन्नारायण। अत्र सञ्चाल्यमानस्य ऊनविंशतितम विश्वसम्मेलनस्य शोभां संवर्धयतः अत्र समुपस्थितवतः वैदिकदेशस्य अस्य नेपाल् राष्ट्रस्य अध्यक्षपदवीम् अलङ्कृतवतः श्रीमतः श्रीरामचन्द्र पौडेल् महोदयस्य आयुष्यम् आरोग्यं कामयमानाः अग्रे भूयानि मङ्गलानि आशास्महे। अन्ये महोदयाः संस्कृतवाङ्मय परित्राणपरायणाः नानादेशेभ्यः समुपस्थिताः भगवद्बान्धवाः, अस्मिन् विश्वसंस्कृतसम्मेलने सहभागिनः समयोजकाश्च सुहृन्मणयः, सर्वेभ्यः तत्र भवद्भ्यः हृदयपूर्वकं मङ्गलानि आशास्महे भूयांसि। सहर्षम् अभिनन्दामश्च आयोजनम् इदम्। अग्रे संस्कृतवाङ्मयस्य अभिवृद्धये परित्राणाय च भवताम् अयं पावनः प्रयत्नः फले ग्रहिः भवतु। प्रपञ्चेऽस्मिन् परिदृश्यमानाः पदार्थाः वृद्धि ह्रासादिभावविकारान् भजन्ते इति विदन्त्येव विवेकिनः। साम्राज्यानां नागराणां संस्कृतीनां भावविकाराः लोके दृष्टचराः। संस्कृतभाषाविषयेपि नियमस्यास्य नास्ति अपवादः। गते काले अस्मिन्नपि देशे संस्कृतभाषायाः ईदृशीं विनाशस्थितिं सर्वेपि प्रत्यक्षं खलु अनुभवम्। प्रायः 12 वर्षात् यावत् तादृशी स्थितिः अत्राप्यासीत्। इतिहासं परिशीलवद्भिः मेधाविजनैः भाषायाः अस्य समुत्तुङ्गविकासः ज्ञातपूर्व एव। विदेशेष्वपि विख्याताः सर्वतो बुद्धिनिश्चयात् इति खलु वदति वाल्मीकिः। अधुनापि तस्याः भाषायाः न केवलम् अपचयः अपि तु अस्पृश्यता च बहुधा अनुभूयते। तत्र अयं तु क्लेशस्य विषयः। तथापि तस्मादपरिहार्येऽर्थे न त्वं शोचितुम् अर्हसि इति बोधयति भगवान् गीताचार्यः। वृद्धि ह्रासादयः न शोकस्य स्थानं भवन्तु, अपि तु अस्याः भाषायाः अभिवृद्धये परित्राणाय च गम्भीरपर्यालोचनेन जागरूकैः भाव्यम्। यस्य कस्यापि समाजस्य संस्कृतेश्च परिचयः अभिवृद्धिश्च भाषामाध्यमेनैव सिद्ध्यतः। एवं समाजस्य संस्कृतेश्च विस्तरणविषयेपि भाषा एव प्रधानभूमिकां वहति, नितराम् उपकरोति च। जनानाम् आशयान् आकाङ्क्षादिकं च भावपूर्णं सुस्पष्टं च आविष्कर्तुं भाषा एव प्रथमम् उपकरणं भवति। निसन्दिग्धं गभीरमपि भावं प्रकटयितुं स्वस्याः असाधारणम् अनितरसाध्यं च सामर्थ्यं संस्कृतभाषा एका एव निरूपयति। किमत्र कारणमिति चेत् एषा एव भाषा सर्वभाषाणां जननी जीवनप्रदा च।
बहुमूल्यानां भावसम्पदां पोषणे संस्कृतभाषायाः प्रभावः विलक्षणः अप्रतिमश्च। भाषायाः वैपुल्यं, कोमलत्वं, गाम्भीर्यादयः भावगाम्भीर्यप्रदर्शनाय मुखद्वाराणि भवन्ति। संस्कृतभाषायाम् एतेषां गुणानां वर्तमानत्वादेव वेदोपबृंहणरूपेण इतिहास, पुराण, दर्शनादि वाङ्मयम् अतिविस्तृत वेदान्त तद्भाष्य व्याख्यानरूपञ्च वाङ्मयं लोके अवततार। ईदृशी वाङ्मयप्रसूतिः न अन्यत्र कुत्रापि प्रपञ्चे दृश्यते। अन्याः भाषाः संस्कृतभाषासविधे दिवादीपायन्ते। अनुभूय एव इमां गैर्वाण्याः शक्तिं वैदेशिका अपि उन्मत्ता अभूवन्। फ्रान्स्, जर्मनी प्रभृतिदेशीयाः संस्कृतस्य इदमेव सौभाग्यं विजानन्तः बहुग्रन्थनिचयम् अस्मद्भारतभूमेः यदा कथञ्चित् सम्पाद्य परिशोधनादिकं च प्राचुर्येण कुर्वन्तः विकासभागिनः सञ्जाताः अद्यापि ते तस्मात् यत्नात् न विरमन्त्येव। शताब्देभ्यः प्राक् देशपालाः सर्वाश्च प्रजाः संस्कृतभाषाव्यवहारेणैव विद्याक्षेत्रं, वैद्यक्षेत्रं, न्यायवाणिज्यादि सर्वं व्यवहारं समचालयन्ति। व्यवहार्यमाणत्वात् इयं भाषा सरला, परिपूर्णा च आसीत्, सार्वजनीना च। सामान्यजनभाषा गीर्वाणी एव आसीत् इति इतिहासश्रेष्ठं श्रीरामायणं स्पष्टीकरोति। श्रीरामः आटविकैः गुहप्रवृत्तिभिः व्यवहरत्। ज्ञानिनाम् अग्रगण्यैः महर्षिसङ्घैः वार्तालापं व्यदधात्। वानरवृक्षकीशवृन्दैश्च मैत्रीं चकार। जटायुप्रभृतिभिः गगनचारिभिः पक्षिभिः भाषणं विदधे। परे समुद्रं प्राप्य राक्षसजातिभिः साकम् अभाषे। कया भाषया एभिः सर्वैः व्यवहारं कृतवान् स्यात्। यद्यपि तेषां पृथक् भाषासु सत्सु संस्कृतभाषा एका एव सरसन्धायिका भाषा सूत्रमणिन्यायेन आसीत् इति ज्ञायते। सा किमर्थम् अलुप्यत अधुना? महता कालेन सा भाषा दुर्भाग्यवशात् दलिताभूत्। सन्ति तत्र बहवो हेतवः। वैदेशिकानां दुराक्रमणं, राष्ट्रसञ्चालकानां कुटिला राजनीतिः, तैरेव प्रेरितानां तत्तत्प्रान्तीयभाषाभिमानिनां दुरभिमानिता, ईदृशैः असूयाग्रस्तमनस्कैः व्याप्तापि संस्कृतभाषा अनादृता आसीत्। तदनु प्राचीन आचार व्यवहार व्यवस्थापि कृशताङ्गता। आहारे, विहारे, व्यवहारे, आहार्ये च वैदेशिकप्रभावः राज्यं चालयति स्म। विद्या औद्योगिकस्तरेषु संस्कृतस्य स्थानमदत्वा स्थानिकानैव भाषाभाषिणां प्राधान्यं च प्राकल्पयन् सर्वकारः अपि। अधुनापि ईदृशी व्यवस्था तत्र वरीवर्ति। किं भवति तेन? संस्कृतभाषा अनाद्रियते। तद्भाषिणां जीवनमेव दुर्भरं भवति। क्रमशः संस्कृतं संस्कृतिश्च विनश्यतः। एवं संस्कृतभाषायाः उपरि विजृम्भमाणेषु आङ्ग्लभाषा अग्रेसरा भवति इति सर्वे जानीमः। एकत्र विद्याविभागे स्थानराहित्यम्, अन्यत्र भृतेरभावः। कञ्चित् कालं विस्मरामश्चेत् यस्य कस्यापि आचारस्य वा भाषाविषये वा विनाश एव फलति। किं पुनः अनादरेण शताभ्यः विदिता भवन्ति चेत् का भाषा जीवेत्? का आचारः अवशिष्येत? नश्यतु इत्येव आङ्ग्लेयानां
तत्र भारतेपि तदनुसारिणां राजनीतिज्ञां च आशयः। तथापि संस्कृतभाषाविषये तेषां तदाशयः विपरीता एव आसीत्। गैर्वाण्याः विनाशं प्रति भूरिपरिश्रमाणामपि तेषां यत्नसाहस्रं सफलं न जातं। किमर्थम्? अस्माकं जन्मकालादारभ्य मरणान्ताः गृह्यसंस्काराः अपरसंस्काराश्च भाषाभिमानिभिर्वा तदितरैर्वा संस्कृतभाषया एव अद्यापि अनुष्ठीयन्ते। तथा जीवति इयं भाषा अधुनापि बहून् जीवयति च। यद्यपि संस्कृतभाषामिमां मृतभाषा इति निरूपणे यत्नशीलाः बहवः अवमान्य अपार्थपरिकल्पनेन तिरस्कुर्वन्ति, तथापि जनाः विवाह दैव आराधनादिविषयेषु संस्कृतभाषाप्रयोगमन्तरा न तृप्तिं भजन्ते। एवमेषा भाषा जीवति, जनहृदयभाषा भूत्वा दैवाराधनसाधनं भूत्वा आचारस्य प्रथमपरिकररूपा भूत्वा मृतसञ्जीवनी विराजते। प्रपञ्चे सम्प्रति आङ्ग्लभाषा अग्रगामिनी भूत्वा स्वस्याः आधिपत्यप्रदर्शनाय तस्यां भाषायाम् अविद्यमानान् बहून् पदञ्चयान् इतरेतरभाषाभ्यः सङ्गृह्य आत्मानं परिपुष्टां मन्यते। तथा सा भाषा बहुमुखी व्याप्तिम् अभजत्। केचन पण्डितं मन्यमानाः पृच्छन्ति यदस्याः संस्कृतभाषायाः अभावे का हानिः? आङ्ग्लेनैव सर्वं कर्तुं शक्यते खलु? प्रपञ्चे सर्वत्र आङ्ग्लेन खलु सर्वव्यवहारः चलति इति। किमिदं वास्तवं वा इति विचारणीयम्। आङ्ग्लभाषां लवलेशम् अस्पृष्ट्वा वर्तमानकाले स्वकीयेनैव विज्ञानेन साङ्केतिकपरिज्ञानेन अमेरिका इत्यादि विकसितानपि देशान् भीषयति चैनादेशः। तमेव अनुसरन्ति केचन कोरिया, फ्रान्स्, जर्मनी प्रभृतयः देशाः। आङ्ग्लभाषां ते न सहन्ते, किन्ते विकासविहायसि न विहरन्ति। एवं विनापि संस्कृतभाषां विज्ञानविकासप्राप्तौ किमेषा भाषा आवश्यकी अवलम्बनीया भवति वा इति प्रश्नः अस्माकं पुरतः तिष्ठति। अत्र सूक्ष्मदृशा परिशीलनीयः कश्चन विषयः विद्यते, अवधानेन किञ्चित् श्रूयताम्। केवलं भौतिकवित्तविकासमेव अस्माकं लक्ष्यं, साङ्केतिकवैज्ञानिकप्रगतिमेव वाञ्छामश्चेत् तत्र संस्कृतस्य अपेक्षा मास्तु। तेन भौतिकविज्ञानेन खलु अधुना मानवः मानवमेव द्वेष्टि, नरमेधं कुरुते, उग्रवादी भवति, दुरहंकारी वर्धते। पश्यत, रशिया, उक्रेन्, इस्रायेल्, गाजा, इरान्, अमेरिका इत्यत्र किं जायते? किं न पश्यामः? ऑपरेशन् सिन्धूर् किमर्थम् आवश्यकमासीत्? भारतदेशस्य यत्र शुष्कविज्ञानेन साक्षरता वर्धते तत्र सैव विपरीता भूत्वा राक्षसतां दर्शयति। मनसि वर्तमानाम् आर्द्रतां शोषयति। आसुरी प्रवृत्तिरेव आक्रमति तेषां मनांसि। परेषां परिपीडनाय प्रकृतिविनाशाय च पर्यवस्यति तेषां ज्ञानम् इति दृष्टचरमेव अस्माभिः। पर्यावरणविनाशं, परस्परविद्वेषम्, उग्रवादविजृम्भणं च वयं नितरां नेच्छामः। यदा भौतिकसम्पदः, विज्ञानं, विकासः सन्मनुष्यहस्ते भवन्ति तदा परोपकाराय भवन्ति, दमाय भवन्ति। तयैव उग्रवादिहस्ते मदमेव खलु जनयन्ति, विनाशाय च भवन्ति। सन्मनुष्यनिर्माणे
मनुष्य मानवता सौगंध्य साधने आर्द्रतापूर्णायाः भाषायाः भूमिका बहु वर्तते। भाषा खलु भावस्य स्रोतो भवति। संस्कृतभाषामन्तरा नान्या भाषा मनोविकासे हृदयस्य आर्द्रता पोषणे वा समर्था भवितुम् अर्हति। भौतिकः विकासः श्रीरामायण भागवतादिग्रन्थेषु लभ्यते। साकं भगवद्गीतादिषु बहुषु ग्रन्थेषु आत्मौपम्येन सर्वत्र समं पश्यति इति समतादृष्टिं सहानुभूतिप्रवृत्तिं लभामहे। भूः पादौ इस्य नाभिर्वेदसु इत्यादिषु प्रकृतिं प्राणिजातं च परमात्मशरीरत्वेन संभाव्य आराधनं संरक्षणं सुपोषणं बोधयन्तः आन्तरमनोविकासं संवर्धयति इयं संस्कृतभाषा। बाल्यादारभ्य अस्माकं हृदयेषु इयं भाषा उपदेशबाहुल्येन सुष्ठत्वम् उग्रवादित्वं क्रूरत्वादि आसुरी प्रवृत्तिं द्रावयित्वा दैवी प्रकृतिम् उदात्तत्वं ममता मानवत्वादि सुगुण संपदः पूरयति। संस्कृतभाषायामेव ईदृश स्वभावः वर्तते। यदि उद्रिक्त समाजं विहाय उदात्त समाजं भावी प्रजाभ्यः दातुम् इच्छामः तदा सर्वाङ्गीण विकासमूलां संस्कृतभाषामेव सर्वभावेन आश्रयामः। तस्याः प्रसारणे कृतनिश्चया भवामः। सामान्यजनानामपि यथा व्यवहाराय कल्पेत तथा अस्याः विकासाय यतिष्यामः। प्रयोक्तॄणाम् अभावेपि लैटिन् हिब्रू इत्यादि भाषाः मृतभाषाः इति न कोऽपि वदति। यतां प्रयोक्तॄणां सताम् इमां दैवीं वाचं कथं मृतभाषा इति अंगीकुर्मः। तथा प्रलपतां मूर्खाणां कृपणानां दुर्वादान् सौमनस्येन निरस्य तेषां दुष्टानां मानसपरिवर्तनाय सन्मार्गप्रवर्तनाय च यतिष्यामहे। भगवन्तं च प्रार्थयामहे। अधुनैव 11 वर्षेभ्यः अस्मात् भारतस्य प्रधानमन्त्री महोदयस्य माननीय नरेन्द्र मोदी महोदयस्य आगमनानन्तरं भारतदेशे एवमेव सम्प्रति नेपाल देशे सहृदयाः सात्विकाः परिपालकाः श्रीमन्तः रामचन्द्र पौडेल् महोदयः अध्यक्षरूपेण समवेताः खलु संस्कृतेश्च परिवर्धने यत्नशीलाः दृश्यन्ते। अतएव इयं दैवी वाणी सत्वरमेव विकासपूर्णा सर्वाराध्या च भविष्यति इति संभावयामः। महतो हर्षस्य अयं विषयः। संस्कृतभाषायाम् एकैकस्याप्यक्षरस्य कश्चन धातुः मूलं भवति। न अन्यासु भाषासु ईदृशी सुस्थिरा व्यवस्था दृश्यते। प्रकृतेः पृथगर्थः प्रत्ययस्य समग्रोऽर्थः उपसर्गाणां भिन्नार्थाः एतादृश त्रिविक्रमस्वरूपधारण सामर्थ्यं सौकर्यम् अन्यत्र कुत्रापि भाषासु न दृश्यते। संस्कृतभाषायाः निजसम्पत्तिरियं विश्वभाषाणां विकासमूलबीजस्य अस्य भाषास्वरूप निवासवृक्षस्य संरक्षणे वयं कटिबद्धा भवेम। उग्रवादरहितं शान्तिकामुकं सौभ्रातृवर्धनं विकासपूर्णं च समाजनिर्माणं परिकाङ्क्षमाणा तदर्थं तत्पोषकाम् अद्वितीयाम् इमाम् एव संस्कृतभाषां परिरक्षामः। अस्य भाषा संरक्षण महोद्यम रथस्य सारथ्यं सर्वे भवन्तः कुर्वन्तु।
विद्याधिदेवः श्रीलक्ष्मीहयवदनः तादृशीं शक्तिं सर्वेभ्यः प्रयच्छतु इति प्रार्थयमानाः हृदयपूर्वकं सर्वेभ्यः भूयांसि मङ्गलानि आशास्महे। जय श्रीमन्नारायण।